CIET NCERT द्वारा प्रस्तुतमस्ति सप्तमकक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकम्। नवमः पाठः, पृष्ठसङ्ख्या 96। अत्र पृष्ठे दक्षिणभागे एकं QR code अस्ति। अत्र QR code मध्ये पाठसम्बद्धाम् अन्यां सामग्रीं प्राप्नुमः। अन्नाद् भवन्ति भूतानि। अत्र पृष्ठे वनस्य चित्रमस्ति। वने एकः सरः वर्तते। तत्र जलमध्ये एकः गजः विहरति। कानिचन पुष्पाणि सन्ति, प्रस्तराणि सन्ति, मध्ये च लघुकीटपतङ्गाः मीनाश्च विरमन्ते। एकः कृषकः पार्श्वे स्वपत्न्या सह धान्यं छिद्यते। तटे च एकः वृक्षः अस्ति। वृक्षस्य उपरि एकः मयूरः केकां करोति। तत्र एकः उल्लूकः अपि अस्ति। वृक्षे फलानि च सन्ति। पार्श्वे एका तितीलिका उड्डीयते। एकः श्येनः आकाशे सञ्चरति। मेघात् विद्युत् स्फुरति। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिः च। भारतस्य विशिष्टं प्राचीनं ज्ञानं संस्कृताश्रितं वर्तते। संस्कृतिः अपि संस्कृताश्रिता भवति। अस्माकं प्राचीनाः ऋषिमुनयः, विद्वांसः, गणितज्ञाः, खगोलविज्ञानिनः, भूगर्भशास्त्रज्ञाः, शिल्पकलाप्रवराः, सङ्गीतनाट्यकलाविशारदाः, तन्त्रज्ञाननिपुणाः, आयुर्वेदादिवैद्यशास्त्रधुरन्धराः, जलवायुप्रकृतिवातावरणज्ञाः, वास्तुस्थापत्यकलाप्रवराः, जीवशास्त्रस्य, रसायनशास्त्रस्य, लोहशास्त्रस्य विज्ञातारः, राजनीतिज्ञाः, अर्थशास्त्रज्ञाः, मनोविज्ञानिनः, तर्कनिष्णातारः, पाकशास्त्रविशिष्टाः, सौन्दर्यशास्त्रज्ञाः, नीतिशास्त्रनिपुणाः, विधिविधानपारङ्गताः, धर्मशास्त्रप्रवीणाः, सृष्टिविज्ञानज्ञाः, आचार्याः भारतवर्षस्य यशः चतुस्त्रिषु दिक्षु विस्तारितवन्तः। अधुनापि संस्कृतग्रन्थान् आश्रित्य अनेके जनाः वैज्ञानिकाः शोधं कुर्वन्तः सन्ति। भारतीयदर्शनशास्त्रेषु सृष्टेः उत्पत्तिविषये नैके विचाराः प्रतिपादिताः सन्ति। एतादृशाः प्रमुखाः विचाराः वैदिकवाङ्मये लौकिकवाङ्मये च वर्तन्ते। तेषु सृष्टिक्रमस्य विषये वयं पठामः। अत्र पृष्ठे माता पुत्र्योः संवादः वर्तते। पुत्री: अम्ब, मम काचित् जिज्ञासा अस्ति। वयं मनुष्याः, प्राणिनः, कीटाः च कथं भूलोके आगताः? माता: वत्से, तदर्थं भवती प्रथमं पृथिव्याः उत्पत्तिक्रमं जानीयात्। पुत्री: अहो, रोचकं स्यात्, कृपया श्रावयतु। माता: अस्तु। प्रथमं ब्रह्मणः आकाशस्य उत्पत्तिः अभवत्। पुत्री: ब्रह्म इत्युक्ते किम् अम्ब? माता: ब्रह्म इत्युक्ते चेलनाशक्तिः, ऊर्जा वा सर्वत्र व्याप्ता अस्ति। यथा आकाशः अणु च सर्वत्र व्याप्तः अस्ति। पृष्ठसङ्ख्या 97। पुत्री: अनन्तरं? माता: आकाशात् वायुः उत्पन्नः। पुत्री: अम्ब, पृथिवी कदा उत्पन्ना? माता: शृणोतु, वदामि। वायुः अग्निः उत्पन्नः। पुत्री: एतत् सर्वं किमर्थम् अम्ब? साक्षात् मनुष्याणाम् उत्पत्तिं वदतु। माता: अयि वत्से, एतत् सर्वं नास्ति चेत् कथं मनुष्याः प्राणिनः वा जीवन्ति? पुत्री: जलम्, आहारः, वायुः च अस्ति चेत् पर्याप्तं खलु? माता: आम्। अतः तेषामपि उत्पत्तिं जानातु। पुत्री, तर्हि अग्नेः कस्य उत्पत्तिः अभवत्? माता, अग्नेः जलस्य उत्पत्तिः अभवत्। पुत्री, जलात् मनुष्यस्य उत्पत्तिः खलु? माता, नैव वत्से, जलात् पृथिव्याः उत्पत्तिः अभवत्। रिपीट्, अभवत्। पुत्री, अहो सत्यम्, अहं विस्मृतवती एव। पृथिव्याः तु प्राणिनः मनुष्याः च उत्पन्नाः। माता, न हि पृथिव्याः औषधीनां सस्यानां वृक्षादीनां च उत्पत्तिः अभवत्। पुत्री, अहो अद्भुतम्। माता, सस्येभ्यः आहारस्य उत्पत्तिः अभवत्। पुत्री, आम्, आहारस्य उत्पत्तेः परं भूमौ सर्वमपि आगतमेव। आहारात् कीटाः प्राणिनः मनुष्याः उत्पन्नाः खलु अम्ब। पृष्ठसङ्ख्या 98। माता, अहो मम पुत्री बहु चतुरा अस्ति, सत्यम् उक्तवती भवती। पुत्री, अम्ब भवती एतत् सर्वं कथं जानाति? माता, अहम् आधुनिकं रसायनशास्त्रम् उपनिषद्ग्रन्थान् च पठितवती। पुत्री, अहो अहमपि उपनिषदं पठामि अम्ब। माता, सत्यं वत्से, अवश्यम् उपनिषद्ग्रन्थाः पठनीयाः, यतः अस्माकं भारतस्य मौलिकं ज्ञानं तु तेषु निहितमस्ति। तेन अस्माकं जीवनस्यापि उत्कर्षः भवति। वयं शब्दार्थान् जानीमः। शब्दः अर्थः हिन्दी इंग्लिश मातृभाषया अर्थं लिखन्तु। भूतानि प्राणिनः समस्तप्राणिगण ऑल लिविंग बीइंग। अम्ब भो मातः, माँ ओ मदर। ब्रह्म समष्टि चिति शक्तिः, सर्वव्याप्तः परमेश्वरः, सर्वत्र व्याप्त चेतन शक्ति व ऊर्जा अथवा सृष्टिकर्ता। Omnipresent conscious power and energy. ब्रह्मणः सर्वव्याप्त परमेश्वरात् सृष्टिकर्ता से, from universal power and creator. काचित् का अपि, कोई, समवन। जिज्ञासा ज्ञातुम इच्छा, जानने की इच्छा, क्यूरियोसिटी। तदर्थम अतः इसलिए, फॉर that matter. उत्पत्ति क्रमम उत्पत्तेः क्रमम, उत्पत्ति का क्रम, ऑर्डर ऑफ ओरिजिन। जानीयात अवगच्छेत्, जानना चाहिए, should know. वत्से हे पुत्री, बेटी, डियर डॉटर। अग्नेः वह्नेः आग से, फ्रॉम फायर। विस्मृतवती न स्मृतवती, भूल गई, फॉरगॉट। औषधीनाम औषधि, रिपीट, औषधोपयोगी पादपानाम, जड़ी बूटियों का, ऑफ हर्ब्स। उक्तवती अवदत्, बोली, she said. पठनीयम पठेत, पढ़ना चाहिए, should be read. रसायन शास्त्रम रसशास्त्रम, रसायन शास्त्र, केमिस्ट्री। अत्र मातृभाषया अर्थं लिखन्तु। रिक्तस्थानानि वर्तन्ते। स्वस्वमातृभाषया शब्दानाम् अर्थम् अत्र आत्मना लिखन्तु। पृष्ठसङ्ख्या 99। वयम् अभ्यासं कुर्मः। प्रश्नसङ्ख्या 1। अधः प्रदत्तानां प्रश्नानां पूर्णवाक्येन उत्तरं लिखन्तु। क. पुत्र्याः जिज्ञासा का? ख. कस्मात् आकाशस्य उत्पत्तिः अभवत्? ग. अग्नेः कस्य उत्पत्तिः अभवत्? घ. पृथिव्याः केषाम् उत्पत्तिः अभवत्? ङ. आहारात् के उत्पन्नाः? च. माता किं किं पठितवती? प्रश्नसङ्ख्या 2। पाठं पठित्वा रिक्तस्थानेषु समुचितं पदं लिखन्तु। क। अम्ब, मम काचित् रिक्तस्थानम् अस्ति। ख। प्रथमं रिक्तस्थानम् आकाशस्य उत्पत्तिः अभवत्। ग। साक्षात् रिक्तस्थानम् उत्पत्तिं वदतु। घ। रिक्तस्थानं कीटाः, प्राणिनः, मनुष्याः उत्पन्नाः खलु अम्ब। ङ। अहम् आधुनिकं रिक्तस्थानं च पठितवती। च। अस्माकं रिक्तस्थानं ज्ञानं तेषु एव निहितम् अस्ति। अत्र रिक्तस्थानानि आत्मना पूरणीयानि सन्ति। प्रश्नसङ्ख्या 3। उदाहरणानुसारम् अधः प्रदत्तानां शब्दानां वचनपरिवर्तनं कुर्वन्तु। शब्दः एकवचनं, द्विवचनं, बहुवचनम्। आहार, आहारात्, आहाराभ्याम्, आहारेभ्यः इति उदाहरणं प्रदत्तमस्ति। अन्यानि आत्मना रिक्तस्थानेषु लिखन्तु। मनुष्य रिक्तस्थानं, रिक्तस्थानं, रिक्तस्थानं। वृक्ष रिक्तस्थानं, रिक्तस्थानं, रिक्तस्थानं। पृष्ठसङ्ख्या 100। अग्नि, अग्नेः, अग्निभ्याम्, अग्निभ्यः इति उदाहरणं प्रदत्तमस्ति। उदाहरणवत् अन्येषां शब्दानां रूपं रिक्तस्थानेषु आत्मना लिखन्तु। मुनि रिक्तस्थानं, रिक्तस्थानं, रिक्तस्थानं। पेटिका, पेटिकायाः, पेटिकाभ्यां, पेटिकाभ्यः इतिवत्। वाटिका रिक्तस्थानं, रिक्तस्थानं, रिक्तस्थानं। माला रिक्तस्थानं, रिक्तस्थानं, रिक्तस्थानं। कूपी, कूप्याः, कूपीभ्यां, कूपीभ्यः इति प्रदत्तमस्ति। इतिवत्। नदी रिक्तस्थानं, रिक्तस्थानं, रिक्तस्थानं। नगरी रिक्तस्थानं, रिक्तस्थानं, रिक्तस्थानं। रिक्तस्थानेषु उचितपदानि लिखन्तु। प्रश्नसङ्ख्या 4। उदाहरणानुसारम् अधः रेखाङ्कितानि पदानि आश्रित्य प्रश्ननिर्माणं कुर्वन्तु। क। माता आपणात् गृहम् आगच्छति। अत्र आपणात् इति रेखाङ्कितं पदमस्ति। अत्र एकम् उदाहरणम् उत्तररूपेण प्रदत्तमस्ति। यथा अस्य उत्तरमस्ति। क। माता आपणात् गृहम् आगच्छति। अत्र आपणात् इति रेखाङ्कितं पदमस्ति। अस्य उत्तरमस्ति माता कुतः इति रेखाङ्कितं पदं गृहम् आगच्छति। अन्यत् अस्ति माता कस्मात् गृहम् आगच्छति। कस्मात् इति रेखाङ्कितं पदमस्ति। अत्र उत्तरद्वयं प्रदत्तमस्ति। इतिवत् रेखाङ्कितपदानां स्थाने प्रश्ननिर्माणं कुर्वन्तु। ख। राजेशः विद्यालयात् पुस्तकम् आनयति। विद्यालयात् इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानं, रिक्तस्थानं। ग। विकासः महेशात् लेखनीं स्वीकृतवान्। महेशात् इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानं, रिक्तस्थानं। घ। माता गृहात् पुत्रं पश्यति। गृहात् इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानं, रिक्तस्थानं। ङ। हिमालयात् गङ्गा प्रवहति। हिमालयात् इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानं, रिक्तस्थानं। प्रश्नसङ्ख्या 5। अधः प्रदत्तानि पदानि पठन्तु। तेषां पदानां पर्यायपदानि पाठेषु सन्ति। तानि चित्वा निर्देशानुसारं पदरञ्जन्यां लिखन्तु। एका पदरञ्जनी अत्र उपस्थिता अस्ति। अत्र वर्णानां ब्लाक् सन्ति। सङ्ख्या लिखिता अस्ति 1 2 3 4 5 6 7 8 इतिवत्। अत्र सङ्ख्या मध्ये किञ्चित् अन्तरालः वर्तते। तत्र 3 वा 4 वा बाक्स् सन्ति। अत्र बाक्स् मध्ये एकैकशः वर्णं लेखनीयमस्ति। यथा उत्पत्तिः इति पदनिर्माणाय प्रथमे ब्लाक् मध्ये उ इति लिखितमस्ति, द्वितीये अर्ध त पकार च अर्थात् त्प इति लिखितमस्ति, तृतीये च तिः इति लिखितमस्ति। मिलित्वा एकसङ्ख्यातः द्विसङ्ख्यां यावत् उत्पत्तिः इति निष्पन्नम्। अनन्तरं च उ इत्यतः लम्बवत् यदि गणयामः तर्हि उ इति वर्णेन प्रारभ्य उ अग्रे ब्लाक् मध्ये अर्धतकार ककारश्च क अग्रे च अर्षः अर्थात् उत्कर्षः इति लम्बवत् ब्लाक् पूर्यते। एवं प्रकारेण सर्वेषु ब्लाक् मध्येषु लेखनीयमस्ति। वामतः दक्षिणम्, उपरिष्टात् अधः, एवं प्रकारेण। अत्र पदानि प्रदत्तानि सन्ति। वामतः दक्षिणम्, एकं जन्म, त्रीणि अक्षराणि, द्वे मातः अक्षरद्वयं, त्रीणि सत्यम् अक्षरद्वयं, चत्वारि अपि एकम् अक्षरं, पञ्च ओषधीनां त्रीणि अक्षराणि, षट् तदर्थम् अक्षरद्वयं, सप्त कस्मिन् समये अक्षरद्वयम्, उपरिष्टात् अधः एकम् उन्नतिः त्रीणि अक्षराणि, द्वे समाप्तं चत्वारि अक्षराणि, त्रीणि गगनस्य चत्वारि अक्षराणि, चत्वारि बुद्धिमती त्रीणि अक्षराणि, पञ्च सकलम् अक्षरद्वयं, षट् ततः परं चत्वारि अक्षराणि, सप्त किल अक्षरद्वयं। यथा वर्ड् गेम् मध्ये अर्थात् शब्दक्रीडा भवति तद्वत् अत्रैव पूरणीयमस्ति। प्रश्नसङ्ख्या 6। उदाहरणानुसारं कः कस्मात् विद्यां प्राप्तवान् इति पूर्णवाक्येन लिखन्तु। एका तालिका अस्ति शिष्यः, अपरा च वर्तते आचार्यः। क एकम् उदाहरणं प्रदत्तमस्ति। शिष्यः शुक्राचार्यः, तस्य आचार्यः वर्तते महादेवः। शुक्राचार्यः महादेवात् विद्यां प्राप्तवान् इति वाक्यनिर्माणं कृतमस्ति। पदानि प्रदत्तानि सन्ति, पदानि योजयित्वा वाक्यनिर्माणम् अत्र करणीयमस्ति। ख पद्मपादः शङ्कराचार्यः रिक्तस्थानं, ग विवेकानन्दः आचार्यः रामकृष्णः रिक्तस्थानं, घ रामः तस्य आचार्यः वसिष्ठः अग्रे रिक्तस्थानं। रिक्तस्थानेषु उत्तराणि लिखन्तु। पृष्ठसङ्ख्या 200। घ भीष्मः परशुरामः रिक्तस्थानं, ङ चन्द्रगुप्तः चाणक्यः रिक्तस्थानं, च अर्जुनः द्रोणाचार्यः रिक्तस्थानं। रिक्तस्थानेषु वाक्यानि लिखन्तु। प्रश्नसङ्ख्या 7। अधः प्रदत्तानि वाक्यानि पठित्वा मातृभाषया अथवा प्रान्तीयभाषया अथवा आङ्ग्लभाषया वा अनुवादं कुर्वन्तु। क राधा नगरात् आगच्छति अग्रे रिक्तस्थानं, ख विनयः वृक्षात् पुष्पाणि चिनोति अग्रे रिक्तस्थानं, ग सन्दीपः कार्यालयात् गृहं गतवान् रिक्तस्थानं, घ भगिनी दूरात् वाहनं पश्यति रिक्तस्थानं, ङ महेशः शालायाः गृहम् आगतवान् रिक्तस्थानं, च बालः कपाटिकायाः धनं स्वीकरोति रिक्तस्थानं। रिक्तस्थानेषु तस्य तस्य वाक्यस्य अनुवादं लिखन्तु। योग्यता विस्तरः। अत्र एका मञ्जूषा प्रदत्ता वर्तते। अत्र इदम् अवधेयम्। तस्माद्वा एतस्मात् आत्मनः आकाशः सम्भूतः, आकाशात् वायुः, वायोरग्निः, अग्नेरापः, अद्भ्यः पृथ्वी, पृथिव्या ओषधयः, ओषधिभ्यो अन्नम्, अन्नात् पुरुषः इति तैत्तिरीयोपनिषत् 2.1.2। पृष्ठसङ्ख्या 300। आधुनिकरसायनशास्त्रं केमिस्ट्री। द्रव्याणां स्थितयः, स्टेट् आफ् मेटर्, द्रव्याणां स्थितिः अत्र चित्रमाध्यमेन वर्णितम् अस्ति। चत्वारि चित्राणि प्रदत्तानि सन्ति। प्रथमे चित्रे घनत्वं किम् इति वर्णितम् अस्ति। अत्र चित्रे श्वेतवर्णः हिमशृङ्गः वर्तते। तस्य अधोभागे केचन बिन्दवः सन्ति, यैः घनस्य संरचना प्रदर्शिता वर्तते। बिन्दवः परस्परं रेखया सम्मील्यन्ते, तर्हि घनत्वं किम् इति प्रदर्शितं वर्तते। अपरस्मिन् चित्रे द्रवस्य स्थितिः वर्णिता अस्ति। जलस्य चित्रमस्ति, तस्य अधोभागे केचन बिन्दवः सन्ति, रेखया एते बिन्दवः योजिताः सन्ति, किञ्चित् दूरे सन्ति, परञ्च परस्परं सम्बद्धाः वर्तन्ते। तृतीये चित्रे गैस् इति संरचना प्रदर्शिता अस्ति। मेघानां चित्रं वर्तते, तस्य अधोभागे केचन बिन्दवः सन्ति, बिन्दवः वितताः सन्ति, रेखा तान् न योजयते। चतुर्थे चित्रे पर्वते विद्युत् स्फुरति, तस्य अधोभागे धन ऋण इति चिह्नानि प्रदर्शितानि सन्ति। ते परस्परं धनं ऋणं च कथं प्रतिक्रियां कुर्वन्ति इति चित्रितमस्ति। परियोजनाकार्यम्। एकं, भारतस्य गणितज्ञानां प्राचीनविज्ञानिनां खगोलविज्ञानिनां चित्राणि सङ्गृह्य अधः तेषां नामानि लिखित्वा एकं भित्तिपत्रं कुर्वन्तु। द्वे, प्राचीनभारतस्य राज्यानां नामानि तेषाम् आधुनिकनामानि च लिखन्तु, यथा इन्द्रप्रस्थः, देहली, कर्णपुरं, कानपुर। त्रीणि, मातृभाषायां प्रान्तीयभाषायां वा पदरञ्जन्याः सुडोकु निर्माणं कुर्वन्तु। चत्वारि, कक्षायां संस्कृतस्य वस्तुप्रदर्शिन्याः आयोजनं कुर्वन्तु। पञ्च, भवतः अथवा परिवारजनानां जन्मदिनोत्सवे न्यूनातिन्यूनम् एकस्य वृक्षस्य आरोपणं कुर्वन्तु, प्रतिदिनं जलेन सिञ्चन्तु। इति नवमः पाठः समाप्तः। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं, ध्वन्याङ्कनं वीरेन्द्र रावत, वाचनस्वरः डॉक्टर चंचल झा, निर्माणसहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली भारतम्। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं, ध्वन्याङ्कनं वीरेन्द्र रावत, वाचनस्वरः डॉक्टर चंचल झा, निर्माणसहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली भारतम्।